गणपते तमेवं प्रत्यक्षं तत्त्वमसि तमेवं केवलं कर्तासि तमेवं केवलं दत्तासि तमेवं केवलं हस्तासि तमेवं सर्वं कल्यं ब्रह्मासि तं साक्षादस्मि नित्यं ऋतं वक्षि सत्यं वक्षि अवत्वाहम् अवक्तारम् अवधोतारम् अवधातारम् अवधातारम् अवाञ्छनमाशिष्यम् अपश्चत्राहातु अपरस्तात्राहातु उत्तरात्राहातु अदक्षिणात्राहातु अचतुरात्राहातु अदशत्राहातु सर्वमहं पारिवाचमनाहातु महागणाधिपतिदेवताभ्यो नमः। प्रणम्यां शिरसा देवं गौरीपुत्रविनायकं भक्ताभासं स्मरे नित्यं आयुकामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयं तृतीयं कृष्णपिङ्गाक्षं गजवत्तकं चतुर्थकं लम्बोदरं पञ्चमं च सप्तमिकरमेवं च सप्तविघ्नराजां च धूमवर्णसदास्तवं नवमं पालसिंहं च दशमन्तविनायकम् एकादशं गणपतिं द्वादशविनायकं द्वादशैता नामांसि संध्या या पठेन संख्य भयन्तश्च सर्वदिग्विक्रम प्रभो विद्यास्थिरवते विद्यां नमः आकृष्णेन वर्तमानो निवेशनं समुच्यन्ते यरुणहीनो देवायाति भुवनानि पश्यन् अग्निं दूतं प्रतीमहि होतारं विश्ववेदं क्षेत्रं तद्दशवशरोचनादेवता पश्चादेवता देवताभ्यो नमो नमः। ओं नमस्ते ओं त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनकामय बन्धनां स्योदुःखी यमामुताः दत्तात्रेयदेवताभ्यो नमः। ध्यायामि ध्यानं समर्पयामि आवायामि रक्तसिंह पादोपाद्यक्षेयं त्याचन्मनीं समर्पयामि। ओं सहर्षदीर्षा पुरुषः सहस्राक्षरहस्यवान् अभूमि विश्वतो दत्त्वा अत्यदिश्यत दशाङ्गुलं पुरुष एवेदकं सर्वं यद्भूतं मिथ्यभव्यम् उतामृता तत्त्वशेषानः यदन्मे हतिरवति एतावां च महिमा अतोऽध्यायकृतबुधः पादोहस्य विश्वभूतानि कृपारुभ्यां दिवि कृपाभूर्दोदहि पुरुषः पादोश्च भवत्पुनः शतं विश्वन्नक्रामत आसनासने हवि तस्माः विराडधायत विराधरिपुरुषः तदा तक्षरिक्षता तक्षा भूम्यतोपरः तत्पुरुषेण अविशाः देवा यज्ञमतन्वथा वसन्तः शीलाद्यं ग्रीष्ममाः यज्ञाः सर्वजायतः एके च भयारतः गावो जग्रे तस्माः जाता जायः यत्पुरुषं यदव हरितायकल्पयन् मुखं किमस्तौ बाहु काभूरुपादावच्छेदे द्वैषः अज्जागं सूर्यजायतः चन्द्रमासोद्घातः चक्षुसूर्यजायतः मुखानिन्द्रश्चाग्निच्छा प्राणाद्वायुरायता नाभ्यापि अन्तरिक्षं श्रीक्षोदसमवत्सः अज्जागमिशस्त्रोत्राः तथा लोकागकल्पहिं वेदाहमेदं पुरुषं महान्तं पूर्वो देवेभ्यो जातः नमो रसाय ब्राह्मणे वचं ब्राह्मणिनेऽंसा देवा अग्रे बृहन् यस्दैवं ब्राह्मणविद्या